Good morning. Myself is Professor Dr. Rajendra Deshpande. We are in the Ayurved College, Nigri, Pradhikaran, Pune 44. Myself is Professor Dr. R.R. Deshpande, and with me is Samhita expert Dr. Yogita Jamdade Madam. Today is Monday, that is 20th February 2017, and the time is 12 to 1. We are trying to read the Vagbhat in a specific singing manner. So that particular chanting of shlokas in a singing manner will be definitely helpful for the young generation of Ayurveda to recite or to mug up those shlokas by heart. Actually, there are two methods that Charak Chikitsa Sthan we have already read 1 to 30th chapter with Dr. Yogita Jamdade Madam, expert of the Samhita. But those shlok reading were with the Sandhi Vigraha, and Sandhi Vigraha is essential to understand the Sanskrit more easily. But chanting the shlokas in a singing manner is also helpful to recite or to remember those shlokas permanently in our life. Now we will start today Ashtangarudaya Sutra Sthana, chapter number 10, that is Rasabhediya Adhyay, that is classification of the test. I once again request Dr. Jamdade Madam to start this audio session. दशमोऽध्यायः अथातो रसभेदीयम् अध्यायं व्याख्यास्यामः इति हस्माहुरात्रयादयो महर्षयाः श्माम्भोऽग्निश्माम्भुतेज वायवाग्न्यनिलकोऽनिलैः द्वयोल्बणैः क्रमाद्भूतैः मधुरादिरसोद्भवाः तेषां विद्याद्रसं स्वादुं यो वक्त्रम् अनुलिम्पति आस्वाद्यमानो देहस्य लादनोक्षप्रसादनाः प्रियः पिपीलिकादीनाम् अम्लक्षालयते मुखम् हर्षणोरोमदन्तानाम् अक्षिभ्रुवनिकोचनाः लवणस्यन्दैत्यास्यं कपोलगलदाहकृत् तिक्तो विशदयत्यास्यं रसनं प्रतिहन्ति च उद्वेजयति जिह्वाग्रं कुर्वंश्चिमिचिमाङ्कटुः श्रावयत्यक्षिणासास्यं कपोलो दहतीव च कषायो जडयेज्जिह्वां कण्ठस्रोतो विबन्धकृत् रसानामिति रूपाणि कर्माणि मधुरो रसाः आजन्मसात्म्यात् कुरुते धातूनां प्रबलं बलं बालवृद्धक्षतक्षीण वर्णकेशेन्द्रियोजसां प्रशस्तो बृहणः कण्ठ्य स्तन्यसन्धानकृद्गुरुः आयुषो जीवनस्निग्ध पित्तानिलविशापः कुरुतेत्युपयोगेन समेधश्लेष्मजान्गदान् स्थौल्याग्निसादसन्न्यास मेहगण्डार्बुदादिकान् अम्लोऽग्निदीप्तिकृत्स्निग्धो हृद्यपाचनरोचनाः उष्णवीर्यो हिमस्पर्श प्रीणनः क्लेदनो लघुः करोति कफपित्तास्रं मूढवातानुलोमनाः सोऽत्यभ्यस्तः तनौ कुर्यात् शैथिल्यं तिमिरं भ्रमम् कण्डूपाण्डुत्वविसर्प शोफविस्फोटतृज्वरान् लवणस्तम्भसङ्गात बन्धविद्मापनोऽग्निकृत् स्नेहनस्वेदनस्तीक्ष्णो रोचनश्छेदभेदकृत् सोऽतियुक्तोऽस्रपवनं खलतिं पलितं वलिं त्रुट्कुष्ठविषविसर्पान् जनयेत् क्षपयेद्बलम् तिक्तस्वयम् अरोचिष्णुररुचिं कृमितृद्विषं कुष्ठमूर्च्छाजरोत्क्लेश दाहपित्तकफाञ्चयेत् क्लेदमेदोवसामज्ज शकृन्मूत्रोपशोषणाः लघुर्मेद्यो हिमो वृक्षा स्तन्यकण्ठविशोधनाः धातुक्षयानिलव्याधीन् अतियोगात् करोति सः कटुर्गलामयोदर्द कुष्ठालसकशोफजित् प्रणामसाधनस्नेह मेदक्लेदोपशोषणाः दीपनपाचनोरुच्चा शोधनोन्नस्य शोषणाः छिनत्तिबन्धान् स्रोतांसि विवृणोति कपापः कुरुते सोऽतियोगेन तृष्णां शुक्रबलक्षयम्
मूर्च्छामाकुञ्चनं कम्पं कटिपृष्ठादिषु व्यथाम् कषायपित्तकफः गुरुरस्रविशोधनाः पीडनोरोपणशीतक्लेदमेदो विशोषणाः आमसंस्तम्भनोग्राही वृक्षोतित्वक्प्रसादनाः करोति शीलितस्सोति विष्टम्भात्मानरुद्रुजाः त्रुट्कार्षपौरुषभ्रंश स्रोतोरोधमलग्रहान् घृतक हेम गुडाक्षोड मोचचोच परुषकम् अभीरुवीरापनस राजादनबलातयम् अभीरुवीरापनस राजादनबलात्रयम् मेदे चतस्रपर्णिन्यो जीवन्ति जीवकर्षभो मधुकं मधुकं बिम्बी विदारी श्रावणीयुगम् क्षीरशुक्लातुगा क्षीरी क्षीरिण्यौ काश्मरी सहे क्षीरेक्षुगोक्षुरक्षौद्र द्राक्षादिर्मधुरोगणाः अम्लोधात्रिफलाम्लिका मातुलुङ्गाम्लवेतसं दाडिमं रजतन्तक्रं शुक्रं पालेव तन्दधि आम्रम् आम्रातकं भव्यं कपित्थं करमर्दकम् वरं सौवर्चलं कृष्णं बीडं सामुद्रमोद्भिदं रोमकं पांसुजं शीसं क्षारश्च लवणोगणाः तिक्तपटोलित्रायन्ति बालकोशीरचन्दनं भूनिम्बनिम्बकटुका तगरा गुरुवत्सकं नक्तमालद्विरजनी मुस्तमुर्वाटरूषकं पाठापामार्गकांस्य अयोगुरुचिदन्वयासकं पञ्चमूलं महद्व्याघ्र्यौ विशालादिविशावचा कटुको हिङ्गुमरीच कृमिचित्पञ्चपोलकं कुठेराद्या हरितकाः पित्तं मूत्रम् अरुष्करम् वर्गकषायपथ्याक्षं शिरिषब्खदिरो मधु कदम्बौदुम्बरं मुक्ता प्रवालाञ्जनगैरिकं बालं कपित्थं खर्जूरं विसपद्मोत्पलादि च मधुरं श्लेष्मलं प्रायो जीर्णाशालीयवातुते मुद्गात् गोधूमताक्षौद्रात् सीतायाजाङ्गलामिषात् प्रायोम्लं पित्तजननं दाडिमामलकादृते अपथ्यं लवणं प्रायश्चक्षुषोऽन्यत्र सैन्धवात् तिक्तं कटु च भूयिष्ठम् अवृषं वातकोपनम् ऋते अमृतापटोलीभ्यां शुण्ठी कृष्णारसोन्नताः कषायं प्रायशः शीतं स्तम्भनं चाभयां विना रसाः कट्वम्ललवणा वीर्येणोष्णा यथोत्तरम् तिक्तः कषायो मधुरस्तद्वद् एव च शीतलाः तिक्तः कटुः कषायश्च वृक्षाबद्धमलास्तथा पट्वम्लमधुरा स्निग्धा सृष्टविण्मूत्रमारुताः पटोः कषायस्तस्माच्च मधुरः परमं गुरुः लघुरम्लः कटुस्तस्मादपि च तिक्तकाः संयोगाः सप्तपञ्चाशत् कल्पना तु त्रिषष्ठिदा रसानां यौगिकत्वेन यथा स्थूलं विभज्यते एकैकहीनास्तान् पञ्च दशयान्ति रसाद्विके त्रिके स्वादुर्दशाम्लषट् त्रिन्पटुस्तिक्त एककम् चतुष्केषु दशस्वादुश्चतुरोम्लपटुसकृत् पञ्चकेष्वेकमेवाम्लो मधुरः पञ्चसेवते द्रव्यम् एकं षडास्वादम् असंयुक्ताश्च षड्रसाः षट्पञ्चकः षट् पृथग्रसाः स्युः चतुर्विकौ पञ्चदशप्रकारो भेदाश्रिका विंशतिरेकमेव द्रव्यं षडास्वादमिति त्रिषष्टिः
ते रसानुरसतो रसभेदास्तारतम्यपरिकल्पनया च सम्भवन्ति गणनां समतीता दोषभेषजवशादुपयोज्याः इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने रसभेदियो नाम दशमोऽध्यायः. So my dear friends, at this moment we have completed Ashtanga Hridaya Sutrasthan chapter number 10, and then we can start Ashtanga Hridaya Sutrasthan chapter number 11, Doshadi Vijnaniya Adhyay, that is knowledge of doshas. This chapter is very essential to Madhab for the understanding the Kriya Sharira or Sharira Kriya in Ayurvedic science. So I request Dr. Yogita Jamdade Madam to start the chanting of Ashtanga Hridaya Sutrasthan chapter number 11, Doshadi Vijnaniya Adhyay. एकादशोऽध्यायः. अथातो दोषादिविज्ञानीयम् अध्यायं व्याख्यास्यामः इति हस्माहुरात्रयादयो महर्षयाः. दोषधातुमलामूलं सदा देहस्य तं चलाः उत्साहोच्छ्वासनिश्वास चेष्टावेगप्रवर्तनैः सम्यग्गत्या च धातूनाम् अक्षाणां पाटवेन च अनुगृह्णात्यविकृतः पित्तं पक्यूष्मदर्शनैः शुत्रुड्रुचिप्रभामेधा धीशौर्यतनुमार्दवैः श्लेष्मास्थिरत्वस्निग्धत्व सन्धिबन्धक्षमादिभिः प्रीणनं जीवनं लेपः स्नेहोदाहरणपूरणे गर्भोत्पादश्च धातूनां श्रेष्ठं कर्म क्रमास्मृतम् अवष्टम्बः पुरुषस्य मूत्रस्य क्लेदवाहनं स्वेदस्य क्लेदविधृतिः वृद्धस्तु कुरुते निलाः कार्शकाष्णोष्णकामत्व कम्पानाः शकृद्ग्रहान् बलनिद्रेन्द्रियभ्रंश प्रलापभ्रमदीनताः पीतविन्मूत्रनेत्रत्व क्षुत्रुड्दाहाल्पनिद्रताः पित्तं श्लेष्माग्निसदन रसे कालस्य गौरवं श्वैत्यशैत्यश्रथाङ्गत्वं श्वासकासातिनिद्रताः रसोऽपि श्लेष्मवत् रक्तं विसर्पप्लीहविद्रधीन् कुष्ठवातास्रपित्तास्र गुल्मोपकुशकामलाः व्यङ्गाग्निनाशसम्मोह रक्तत्वग्नेत्रमुद्रताः मांसं गण्डार्बुदग्रन्थि गण्डोरुदरवृद्धिताः कण्ठादिष्वधिमांसं च तद्वद्मेदस्तथाश्रमम् अल्पेऽपि चेष्टिते श्वासं स्पिक्स्तनोदरलम्बनम् अस्त्यध्यस्त्यदिदन्तांश्च मज्जानेत्राङ्गगौरवं पर्वसु स्थूलमूलानि कुर्यात् वृक्षाणि अरुषि च अतिस्त्रीकामतां वृद्धं शुक्रं शुक्राश्मरीमपि कुक्षावाद्मानमाटोपं कौरवं वेदनां सुकृत् मूत्रन्तु बस्तिनिस्तोदं कृतेऽप्यकृतसंज्ञताम् स्वेदोतिस्वेददौर्गन्ध्य कण्डू एवञ्च लक्षयेत् दूषिकादीनपि मलान् बाहुल्यगुरुतादिभिः लिङ्गं क्षिणयनिलिङ्गस्य सादोल्पं भाषिते हितं संज्ञामोहस्तथा श्लेष्म हृद्युक्तामयसम्भवाः पित्ते मन्दोनलशीतं प्रभाहानिः कफे भ्रमाः श्लेष्माशयानां शून्यत्वं रुद्रवश्लथसन्धिता रसेरोक्षं श्रमशोषो ग्लानिशब्दासहिष्णुता रक्तेम्लशिशिरप्रीति शिराशैथिल्यरुक्षताः मांसेक्षग्लानिगण्ड स्पिक्षुष्कता सन्धिवेदनाः अस्न्यस्तितोदशदनं दन्तकेशनखादिषु मेधसी स्वपनं कट्या दीनो वृद्धिकृशाङ्गता अस्न्यस्तितोदशदनं दन्तकेशनखादिषु अस्नां मज्जनिसौशीर्यं भ्रमस्तिमिरदर्शनं शुक्रे चिरात् प्रसिच्येत शुक्रं शोणीतमेव वा तोदोत्यर्थं वृषणयोर्मेढ्रं धूमायतीव च पुरुषे वायुरन्त्राणि सशब्दो वेष्टयन्निव
कुक्षोग्रमति यात्यूर्ध्वं हृत्पार्श्वे पीडयन् वृषम् मूत्रेऽल्पं मूत्रयेत् कृच्छ्रात् विवर्णं सहस्रमेव वा स्वेदे रोमच्युतिस्तब्ध रोमता स्फुटनं त्वचाः मलानामतिसूक्ष्माणां दुर्लक्ष्यं लक्षयेच्छयम् स्वमलायनसंशोष तोदशून्यत्वलाघवैः दोषादीनां यथा स्वञ्च विद्याद्बुद्धिक्षयो विशक् क्षयेण विपरीतानां गुणानां वर्धनेन च वृद्धिं मलानां सङ्गाच्च क्षयं चातिविसर्गताः मलोचितत्वात् देहस्य क्षयो वृद्धेस्तु पीडनाः तत्रास्थनिस्थितो वायु पित्तं तु स्वेदरक्तयोः श्लेष्माशेषेषु तेनेषाम् आश्रयाश्रयिणां मिथाः यदेकस्य तदन्यस्य वर्धनक्षपणौषधम् अस्ति मारुतयोर्नैवं प्रायो बुद्धिर्हि तर्पणात् श्लेष्मणानुगता तस्मात् संशयस्तद्विपर्ययात् वायुनानुगतोऽस्माच्च बुद्धिक्षयसमुद्भवान् विकारान् साधयेत् शीघ्रं क्रमात् लङ्घनगृहणैः वायोरन्यत्र तज्जांस्तु तैरेवोत्क्रमयोजितैः विशेषाद्रक्तवृद्ध्युत्थान् रक्तश्रुतिविरेचनैः मांसवृद्धिभवान् रोगान् शस्त्रक्षाराग्निकर्मभिः शौल्यकार्षोपचारेण मेदोजानस्ति संशयात् जातान् क्षीरघृतैस्तिक्त संयुतैर्वस्यभिस्तथा विवृद्धिजानति सार क्रियया विक्षयोद्भवान् मेषाजमध्यकुल्माष यवमाशद्वयादिभिः मूत्रवृद्धिक्षयोत्थंश्च मेहपृच्छचिकित्सया व्यायामाभ्यञ्जनस्वेद मध्यैः स्वेदक्षयोद्भवान् स्वस्थानस्थस्य कायाग्नेरंशा धातुषु संश्रिताः तेषां सादतिदीप्ताभ्यां धातुवृद्धिक्षयोद्भवाः पूर्वो धातुः परं कुर्यात् बुद्धक्षीणश्च तद्विधम् दोषादुष्टारसैर्धातून् दूषयन्त्युभये मलान् अधो द्वे सप्तशिरसि खानि स्वेदवहानि च मलामलायनानि स्युर्यथा स्वं त्वेष्वतो गदाः ओजस्तु तेजो धातूनां शुक्रान्तानां परं स्मृतं हृदयस्थमपि व्यापी देहस्थितिनिबन्धनम् स्निग्धं सोमात्मकं शुद्धम् ईषद्लोहितपीतकम् यन्नाशेन्यतन्नाशो यस्मिंस्तिष्ठति तिष्ठति निष्पद्यन्ते यतो भावा विविधा देहसंशयाः ओजक्ष्येत कोपशुद्ध्यानशोकशमादिभिः बिभेति दुर्बलो भीक्ष्णं ध्यायति व्यथितेन्द्रियाः दुश्चायो दुर्मनारुक्षो भवेत् क्षामश्च तच्छये जीवनीयौषधक्षीररसाद्यास्तत्र भेषजम् ओजो वृद्धौ हि देहस्य तुष्टिपुष्टिबलोदयाः यदन्नं द्वेष्टि यदपि प्रार्थयेता विरोधितु तत्तत्यजन् समौष्णंश्च तौ तौ बुद्धिक्षयौ जयेत् कुर्वते हि रुचिं दोषा विपरीतसमानयोः वृद्धाः क्षीणाश्च भूयिष्ठं लक्षयन्त्यबुधास्तु न यथा बलं यथा स्वं च दोषा वृद्धा वितन्वते रूपाणि जहति क्षीणाः समाः स्वं कर्म कुर्वते य एव देहस्य समाविवृद्धे त एव दोषा विषमावधाय यस्मात् अतस्ते हितचर्ययैव क्षयाद्विवृद्धेरिव रक्षणीयाः इति श्रीवैद्यपतिसिंहगुप्तसूनो श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने दोषादिविज्ञानीयो नाम 11ोऽध्यायः. So my dear friends, this is the end of Ashtanga Hridaya Sutrasthan chapter number 11. Now again, as the time permits, we are going ahead of chanting the shloks from Ashtanga Hridaya Sutrasthan
chapter number 12. This chapter is regarding the Dosha Bhediya Adhyay, where the classification of doshas are given. For example, types of the Vata, Pitta and Kapha dosha, and there is sites and the actions are mentioned. This chapter is also important for your practice regarding the physiology, pathology and also the treatment part. So I once again request Dr. Yogita Jamdade Madam, who is expert in Samhita, to chant these mantras in singing manner so that the students will be get benefited to remember these shlokas for their lifetime. So let us start Ashtanga Hridaya Sutrasthan, chapter number 12, Dosha Bhediya, that is classification of doshas. द्वादशोऽध्यायः अथातो दोषभेदीय अध्यायं व्याख्यास्यामः इति हस्माहुरादयादयो महर्षयः पक्वाशयकटिसक्ति श्रोत्रास्थि स्पर्शनेन्द्रियं स्थानं वा तस्य तत्रापि पक्वाधानं विशेषताः नाभिरामाशयस्वेदो लसिका रुधिरं रसाः दृक्स्पर्शनं च पित्तस्य नाभिरत्र विशेषताः ऊरकण्ठशिरक्लोम पर्वाण्यामाशयो रसाः मेदोघ्राणं च जिह्वा च कफस्य सुतरामुराः प्राणादिभेदात् पञ्चात्मा वायुप्राणोऽत्र मूर्धगाः ऊरकण्ठचरो बुद्धि हृदयेन्द्रियचित्तदृक् शीवनक्षवथूद्गार निःश्वासान्न प्रवेशकृत् ऊरस्थानमुदानस्य नासानाभिगलांशरे वाक्प्रवृत्तिप्रयत्नोर्जा बलवर्णस्मृतिक्रियाः व्यानोरुधिस्थितः कृत्स्न देहचारी महाजवाः गत्यपक्षेपणोक्षेप निमिषोन्मेषणादिकाः प्रायः सर्वाः क्रियास्तस्मिन् प्रतिबद्धाः शरीरिणाम् समानोऽग्निसमीपस्था कोष्ठे चरति सर्वदाः अन्नं गृह्णाति पचति विवेचयति मुञ्चति अपानोपानगश्रोणि वस्तिमेढ्रोरुगोचराः शुक्रातवशकृन्मूत्र गर्भनिष्क्रमणक्रियाः पित्तं पञ्चात्मकं तत्र पक्वामाशयमध्यगम् पञ्चभूतात्मकत्वेऽपि यत्तेजसगुणोदयात् त्यक्तद्रवत्वं पाकादि कर्मणा नरशब्दितं पचत्यन्नं विभजते सारकिट्टो पृथक् तथा तत्रस्थमेव पित्तानां शेषाणामपि अनुग्रहं करोति बलदानेन पाचकं नाम तत्स्मृतम् आमाशयाशयं पित्तं रञ्जकं रसरञ्जनात् बुद्धिमेधाभिमानाद्यैर्प्रविप्रेतार्थसाधनात् साधकं हृद्गतं पित्तं रूपालोचनतः स्मृतं दुःस्थम् आलोचकं त्वक्स्थं राजकं राजनात्वचाः श्लेष्मा तु पञ्चधा ऊरस्थसतिकस्य स्ववीर्यताः श्लेष्मा तु पञ्चधा ऊरस्थसतिकस्य स्ववीर्यताः हृदयस्यान्नवीर्याच्च तस्थ एवाम्बकर्मणा कफदाम्नां च शेषाणां यत्करोत्यवलम्बनम् अतोऽवलम्बकश्लेष्मा यस्त्वामाशयसंस्थिताः क्लेदकस्योन्नसङ्गात् क्लेदनात् रसबोधनात् बोधकोरसनास्थायी क्षीरसंसोक्षतर्पणात् तर्पकस्सन्धिसंश्लेषात् श्लेषकस्सन्धिषु स्थिताः इति प्रायेण दोषाणां स्थानान्यविकृतात्मनां व्यापिनामपि जानीयात् कर्माणि च पृथक् पृथक् उष्णेन युक्ता वृक्षाद्या वायोः कुर्वन्ति सञ्चयम् शीतेन कोपमुष्णेन शमं स्निग्धादयो गुणाः शीतेन युक्तास्तीक्ष्णाद्याश्चयं पित्तस्य कुर्वते उष्णेन कोपं मन्दाद्यः शमं शीतोपसंहिताः शीतेन युक्ताः स्निग्धाद्याः कुर्वते श्लेष्मणश्चयं शीतेन युक्ताः स्निग्धाद्यः कुर्वते श्लेष्मणश्चयम् उष्णेन कोपन्तैनैव गुणारुक्षादयक्षमम् चयो वृद्धिस्वधाम्नेव प्रद्वेषो वृद्धिहेतुषु
विपरीतगुणेच्छा च कोपस्तुन्मार्गगामिता लिङ्गानां दर्शनं स्वेषाम् अस्वास्थ्यं रोगसम्भवाः स्वस्थानस्थस्य समता विकारा सम्भवश्यमाः क्षयप्रकोपप्रशमा वायोर्विष्मादिषु त्रिषु वर्षादिषु तु पित्तस्य श्लेष्मणशिशिरादिषु चीयते लघुवृक्षाभिरोषधीभिः समीरणाः तद्विधस्तद्विधे देहे कालस्य औष्ण्यात् न कुप्यति तद्विधस्तद्विधे देहे कालस्य औष्ण्यात् न कुप्यति अद्भिरम्लविपाकाभिरोषधीभिश्च तादृशम् पित्तं व्याति चयं कोपन् न तु कालस्य शेत्यताः चीयते स्निग्धशीताभिरुदकौषधिभिः कफाः तुल्येऽपि काले देहे च स्कन्नत्वात् न प्रकुप्यति इति कालस्वभावोऽयम् आहारादिवशात् पुनः चयादीन् यान्ति सद्योऽपि दोषाः कालेऽपि वानतु व्याप्नोति सहसा देहम् आपादतलमस्तकम् निवर्तते तु कुपितो मलोल्पाल्पं जलौघवत् नानारूपैरसङ्ख्यैर्विकारैर्कुपितामलाः तापयन्ति तनुं तस्मात् तद्धेत्वा कृतिसाधनं शक्यन्नैकैकशो वक्तुम् अतः सामान्यमुच्यते दोषा एव हि सर्वेषां रोगाणामेककारणम् यथा पक्षी परिपतन् सर्वथा सर्वमप्यः छायामत्येति नात्मीयां यथा वाक्कृत्स्नमप्यदाः विकारजातं विविधं ऋन्गुणान्नातिवर्तते तथा स्वधातुवैषम्य निमित्तमपि सर्वदा विकारजातं त्रिदोषान् तेषां कोपे तु कारणम् अर्थे रसात्मे संयोग कालकर्म च दुष्कृतं हीनातिमिथ्यायोगेन विद्यते तत्पुनस्थिताः हीनातिमिथ्यायोगेन विद्यते तत्पुनस्थिता हीनो अर्थेनेन्द्रियस्यल्पा संयोगस्वेन नैव वा अतियोगोऽतिसंसर्ग सूक्ष्मभासुरभैरवम् अत्यासन्नातिदूरस्थं विप्रियं विकृतादि च यदक्ष्णावीक्ष्यते रूपं मिथ्यायोगस्य दारुणाः एवम् अत्युच्य पूत्यादीन् इन्द्रियार्थान् यथायथं विद्यात्कालस्तु शीतोष्ण वर्षाभेदात्रिधामताः स हीनो हीनशीतादिरतियोगोऽतिलक्षणाः मिथ्यायोगस्तु निर्दिष्टो विपरीतस्वलक्षणाः कायवाक्चित्तभेदेन कर्मापि विभजेत्त्रिधा कायादिकर्मणो हीना प्रवृत्तिर्हीनशून्यकाः अतियोगोऽतिवृत्तिस्तु वेगोदीर्णधारणं विषमाङ्गक्रियारम्भ पतनस्खलनादिकं भाषणं सामिभुक्तस्य रागद्वेषभयादि च कर्म प्राणातिपातादि दशधायच्च निन्दितं मिथ्यायोगसमस्तोऽसौ इह वामुत्र वा कृतम् निदानमेतद्दोषाणां पितास्तेन नैकधा कुर्वन्ति विविधान् व्याधीन् शाखाकोष्ठास्य सन्धिषु शाखारक्तादयस्त्वक्च बाह्यरोगाय नौहितत् तदाश्रयामशव्यङ्गण्डालज्जार्बुदादयाः बहिर्भागाश्च दुर्नाम गुल्मशोफादयो गदाः अन्तःकोष्ठो महास्रोत आमपक्वाशयाशयाः तत्स्थानाच्छर्दयतिसार कासश्वासोदरज्वराः अन्तर्भागंश्च शोफार्शो गुल्मविसर्पविद्रधि शिरोहृदयवस्त्यादि मर्माण्यस्नाञ्च सन्धयाः तन्निबद्धाः शिरास्नायु कण्डराद्याश्च मध्यमाः रोगमार्गस्थितास्तत्र यक्ष्मपक्षवधारिताः मूर्धादिरोगासन्ध्यस्ति तिकशूलग्रहादयाः स्रंसव्यासव्यधस्वाप सादरुक्तोदवेदनम्
संगांगभंगसंकोच वर्तहर्षणतर्षणं कंपपारुष्यसौशीर्य शोषस्पन्दनवेष्टनं स्तम्भकषायरसता वर्णश्रावोरुणोऽपि वा कर्माणि वायोपित्तस्य दाहरागोष्मपाकिताः स्वेदक्लेदश्रुतिकोथ सदनं मूर्छनं मदाः कटुकाम्लौ रसौ वर्ण पाण्डुरारुणवर्जिताः श्लेष्मणा स्नेहकाठिन्य कण्डूषीतत्वगौरवं बन्धोपलेपसंमित्य शोभापक्त्यतिनिद्रताः वर्णश्वेतौ रसौ स्वादु लवणौ चिरकारिता इति अशेषामयव्यापी यदुक्तं दोषलक्षणं दर्शनाद्यैरवहितस्तत्सम्यगुपलक्ष्ये व्याध्यवस्था विभागज्ञ पश्चात्नातान् प्रतीक्षणम् अभ्यासात् प्राप्यते दृष्टि कर्मसिद्धिप्रकाशिनी रत्नादिसदसज्ञानं न च सासादेव जायते दृष्टापचारजा कश्चित् पूर्वापराधजाः तत्सङ्कराद्भवत्यन्यो व्याधिरेवं त्रिधा स्मृताः यथा निदानं दोषोत्थ कर्मजो हेतुभिर्विना महारम्भोऽल्पके हेतौ वातङ्को दोषकर्मजाः विपक्षशीलनात् पूर्व कर्मजकर्मसंशयात् गच्छत्युभयजन्मा तु दोषकर्मक्षयाक्षयम् विधा स्वपरतन्त्रत्वात् व्याधयोऽन्त्या पुनर्विधा पूर्वजा पूर्वरूपाख्या जाताः पश्चादुपद्रवाः यथा स्वजन्मोपशयाः स्वतन्त्राः स्पष्टलक्षणाः विपरीतास्ततोऽन्ये तु विद्यादेवं मलानपि तां लक्षेदवहितो विकुर्वाणान् प्रतीज्वरम् तेषां प्रधानप्रशमे प्रशमोऽशाम्यतस्तथा पश्चाच्चिकित्सेत्तूर्णं वा बलवन्तम् उपद्रवम् व्याधिक्लिष्टशरीरस्य पीडाकरतरो हि साः विकारनामकुशलो न जिरीयात कदाचन न हि सर्वविकाराणां नामतोऽस्ति ध्रुवा स्थितिः स एव कुपितो दोषः समुत्थानविशेषताः स्थानान्तराणि च प्राप्य विकारान् कुरुते बहून् तस्माद्विकारप्रकृतिर्प्रतिष्ठानान्तराणि च बुद्ध्वा हेतुविशेषांश शीघ्रं कुर्यादुपक्रमम् दुष्यन्देशं बलं कालम् अनलं प्रकृतिं वयाः सत्त्वं सात्मन् तथा आहारम् अवस्थाश्च पृथग्विधाः सूक्ष्मसूक्ष्माः समीक्षेषां दोषौषधनिरूपणे यो वर्तते चिकित्सायां न स्खलति जातु चेत् यो वर्तते चिकित्सायां न स्खलति जातु चेत् गुर्वल्पव्याधिसंस्थानं सत्त्वदेहबलाबलात् दुष्यते अप्यन्यथाकारं तस्मिन्नवहितो भवेत् गुरुं लघुमिति व्याधिं कल्पयंस्तु विविशग्रुवाः अल्पदोषाकलनया पथ्ये विप्रतिपद्यते ततोऽल्पमल्पवीर्यं वा गुरुव्याधौ प्रयोजितम् उदीरयेतरां रोगान् संशोधनम् अयोगताः शोधनं त्वतियोगेन विपरीतं विपर्यये क्षिणुयान्नमलानेव केवलं वपुरस्यति अतोऽभियुक्तः सततं सर्वम् आलोच्य सर्वथा तथा युञ्जीत भैषज्यम् आरोग्याय यथाध्वम् वक्ष्यन्ते यतः दोषा बुद्धिक्षयविभेदिताः पृथक् त्रिन्विधि संसर्गस्त्रिधा तत्र तु तान्नव त्रिनेव समया वृद्ध्या षडेकस्यातिशायने त्रयोदश समस्तेषु षड्वेकातिशयेन तु एकं तुल्याधिकै षट्च तारतम्यविकल्पनात् पञ्चविंशतिमित्येवं वृद्धैः क्षीणैश्च तावताः
एकैकबुद्धी समता क्षयै षट्ते पुनश्च षट् एकक्षयद्वन्द्ववृद्ध्या सविपर्ययापि ते वेदाद्विषष्टिर्निर्दिष्टा षष्ठा स्वास्थ्यकारणम् संसर्गात्रसरुधिरादिभिस्तथेषां दोषां सुक्षयसमता विवृद्धिभेदैः आनन्त्यं तरतमयोगतश्च यातान् जानीयात् अवहितमानसो यथा स्वम् इति श्रीवैद्यपति सिंहगुप्तसूनु श्रीमद्भागवतविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने दोषभेदीयो नाम द्वादशोऽध्यायः. So my dear friends, this is maybe the concluding of our this audio session. In this particular audio session, we have chanted the mantras. Rather, Dr. Yogita Jamdade Madam has kindly chanted all these mantras in a singing manner. In this audio session, we have completed the Ashtanga Hridaya Sutrasthan, chapter number 10, 11 and 12. And from the next audio session, we will start Ashtanga Hridaya Sutrasthan chanting from chapter number 13. So I thank you once again to Dr. Yogita Jamdade Madam for her kind help to the Ayurveda science and the young generation. I wish her all the best, and I wish you all the best also. Take care. Have a nice day. Thank you.